ॐ सर्वश्रुतिशिरोरत्न समुद्भासितमूर्तये वेदान्ताम्बुजसूर्याय तस्मै श्रीगुरवे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लीलाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। उद्भवस्थितिसंहारकारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभाम्। उल्लङ्घ्य सिन्धुः सलिलं सलीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। रामकृष्णमहं वन्दे पूर्णं ब्रह्म सनातनं सच्चिदानन्दरूपोऽपि योऽवतीर्णो युगे युगे। मातरं शारदां वन्दे जगन्मातृस्वरूपिणीं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। शिवानन्दमहं वन्दे तारकेश्वररूपिणं लीलासहचरं नित्यं महापुरुषसंगितम्। अध्यात्म रामायणस्य अयोध्याकाण्डे अष्टमे अध्याये गतदिने अस्माभिरालोचितं यत् मातुलालयात् समागतः भरतः तदनन्तरं भरतमुद्दिश्य उपदेशवचनम् उक्तवान् कुलपुरोहितः वसिष्ठः। स उक्तवान् यत् राज्ञः दशरथस्य निर्देशम् अनुसृत्य शासनम् अनुसृत्य त्वया एव राजसिंहासनारोहणं कर्तव्यमिति। परन्तु एतेन भरतः अतीव विरक्तः सञ्जातः। विरक्तिं प्रति कारणं यत् श्रीरामचन्द्र एव राजाधिराजः। अतएव यावत् तस्य जीवनं चलति, यद्यपि स वनगमनं कृतवान् परन्तु स जीवन्नेव तिष्ठति। अतएव तेन विना, रामचन्द्रेण विना अन्येन केनचित्
राजसिंहासनारोहणम न कार्यम कर्तव्यम वा। अतः तं कुलपुरोहितम् उद्दिश्य उक्तवान् यत् श्वः प्रातरेव वयं सर्वे रामसमीपं गच्छामः। प्रातः सर्वे कैकेयीं विहाय अन्ये ये राजमातरः सन्ति ते तथा अन्ये ये प्रजाजनाः सन्ति सर्वैर्मिलित्वा वयं तत्र गमिष्यामः यत्र विराजते श्रीरामः सीतया लक्ष्मणेन च सह। चीराम्बरं घनश्यामं जटामुकुटधारिणम् राममेव अनुशोचन्तं राम रामेति वादिनम्। एतदेव उक्तं भरतेन कुलपुरोहितं वसिष्ठम् उद्दिश्य। अयोध्यातः निर्गत्य ते आदौ तु गंगायाः तटे विराजते शृंगबेरपुरं तत्र गतवान्। शृंगबेरपुरम् इदानीन्तने काले साम्प्रतिके काले तु शृंग्रोर इति कथ्यते। शृंगबेरपुरम् इति नाम इदानीं न विद्यते। तत्र तु शृंगोर इति प्रयागराजतः प्राय 20 माइल मिते दूरे वर्तते एतद् पुरं। तत्र परिद्युः प्रभाते ते सर्वे निर्गताः। शत्रुघ्न सहित स्तूर्णं यूयम् आयान्तु वा न वा। तस्य संकल्पम् एतादृशः दृढः आसीत्। तस्य संकल्पः एतादृशो दृढः आसीत् यत् स कथयति भरतः यूयम् आयान्तु वा न वा। अन्ये केचन अस्माभिः सह मया सह आगच्छन्तु न वा आगच्छन्तु। अहं शत्रुघ्नेन सह शत्रुघ्न सहितो अहं गमिष्यामि। फलमूल कृताहार शत्रुघ्न सहितो मुने भूमिशायी जटाधारी यावद्रामो निवर्तते। स भूमिशायी जटाधारी भूत्वा यावद्रामो निवर्तते इति निश्चित्य भरतस्तूष्णीम् एव अतस्तिवन्। साधु साधु इति ते तं सर्वे प्रशंसुर्मुदान्विता। भरतस्य एतादृशीं रामभक्तिं दृष्ट्वा तस्य अनासक्तिं दृष्ट्वा निर्लोभं दृष्ट्वा सर्वे तु तस्य प्रशंसनं कृतवन्तः साधु साधु इत्युक्त्वा। प्रायेण मनुष्याणां तु सिंहासनं प्रति पदं प्रति लोभः दृश्यते, परन्तु अत्र स भरतः तस्य अनासक्तिं वैराग्यं राजसिंहासनं प्रति तस्य कोऽपि लोभो नास्ति इति स्पष्टं प्रकटितवान्। एतत् दृष्ट्वा एतत् श्रुत्वा तस्य वचनं तस्य संकल्पं श्रुत्वा रामं प्रति तस्य अविचलितां भक्तिमपि अवगम्य सर्वे साधु साधु इति वचनेन तस्य प्रशंसां कृतवन्तः। ततः प्रभाते भरतं गच्छन्तं सर्वसैनिकाः अनुजग्मुस्सुमन्त्रेण नोदिता साश्वकुञ्जराः। अस्मिन् पुस्तके तु 12 संख्यकः अयं श्लोकः। 12। ततः प्रभाते भरतं गच्छन्तं सर्वसैनिकाः अनुजग्मुः। भरतम् अनुजग्मुः। गच्छन्तं भरतम् अनुजग्मुः। भरतस्तु प्रस्थानं कृतवान् अयोध्यापुरीतः। अयोध्यापुरीतः प्रस्थानादनन्तरं तं अनुजग्मुः। तेन सह अन्ये गतवन्तः केते साश्वकुञ्जराः सैनिकाः। अश्वयुक्ता तथा कुञ्जरयुक्ता। कुञ्जर इत्युक्ते हस्ती।
ते सर्वे तस्य अनुगमनं कृतवन्तः सुमन्त्रेण नोदिताः। सुमन्त्रेण आदिष्टाः निर्देशिताः ते सर्वे तस्य अनुगमनं कृतवन्तः। तस्य इत्युक्ते भरतस्य। छादयन्तो भुवं सर्वे पृष्ठतश्च पार्श्वतो अग्रतः शृङ्गबेरपुरं गत्वा गंगाकुले समन्ततः। छादयन्त आच्छादयन्त परिवेष्टयन्त तस्य भरतस्य परिवेषणं कुर्वन्तस्ते सर्वे कौसल्याद्या राजदारा वसिष्ठ प्रमुखा द्विजा। कौसल्याद्या राजदारा इत्युक्ते तस्य मातरः तथा वसिष्ठ प्रमुखा द्विजा। ये द्विजाकुल पुरोहिताः द्विजजनाः तत्र अयोध्यां निवासं कुर्वन्तः आसन्। ते सर्वे तस्य अनुगमनं कृतवन्तः। यदा गमनं कुर्वन्नासीत् स भरतः तदानीं तस्य शोभा कीदृशी आसीत् एतदेव अत्र वर्णितम्। छादयन्तो भुवं सर्वे पृष्ठतः पार्श्वतो अग्रतः। तस्य भरतस्य एतत् संकल्पं तस्य वैराग्यं तस्य अनासक्तिं दृष्ट्वा सर्वे तु अतीव सन्तुष्टाः सञ्जाताः। अतएव तस्य अनुगमनं सर्वे कृतवन्तः। अनुगमनं सर्वे अकुर्वन्। तदानीं कीदृशी शोभा आसीत् एतदेव अत्र वर्णितम्। भुवं छादयन्तः पृथिवीं छादयन्तः आच्छादयन्तः परिवेष्टयन्तः सर्वे पृष्ठतः पार्श्वतः अग्रतः। उभय पार्श्वतः तथा पृष्ठतः तथा अग्रतः ते सर्वे गमनं कुर्वन्तो आसन्। भरतः शत्रुघ्नेन सह मध्ये तत्र दण्डायमानः सन् अथवा तिष्ठन् सन् तत्र गमनं कृतवान्। शृङ्गबेरपुरं गत्वा गंगाकुले समन्ततः। अयोध्यातः निर्गम्य ते कुत्र आदौ गतवन्तः? शृङ्गबेरपुरं। गुह चण्डालस्य यो आसीत् रामचन्द्रस्य मित्रं रामचन्द्रस्य सखा तस्य स्थानं तस्य पुरम् आसीत् शृङ्गबेरपुरम्। तत् शृङ्गबेरपुरम् आसीत् गङ्गायास्तटे विद्यमानम्। अत्र आदौ शृङ्गबेरपुरं गत्वा गङ्गाकुले समन्ततः उवास महती सेना शत्रुघ्न परिचोदिता। शत्रुघ्नेन परिचोदिता शत्रुघ्नेन परिचालिता सा सेना महती सेना। न केवलं शतसंख्यका सेना परन्तु महती सेना इत्युक्तमत्र। उवास तत्र वासं निवासं कृतवान् गंगाकुले। यत् गंगा तरणं विधातव्यं नावा नौकया वा गंगाया अपरं पारम् आदौ गन्तव्यम्। अतएव निवासं कृतवान् शृङ्गबेरपुरं यत्र विराजते स गुहकः चण्डालः। चण्डालाधिपति निषादाधिपति गुहकः। महती सेना उवास शत्रुघ्न परिचोदिता। शत्रुघ्न भरतेन सह तत्र गमनं कुर्वन् आसीत्। शत्रुघ्नेन तस्य भ्रात्रा सर्वे परिचोदिताः। सर्वा सेना परिचोदिता परिचालिता। तदानीं तु यावत् ते सर्वे शृङ्गबेरपुरं प्राप्तवन्तः तान् सर्वान् दृष्ट्वा गुह निषादाधिपति गुह किंचित् त्रस्त किंचित् विस्मित आशंकित संजातः। अत्र अस्ति आगतं भरतं श्रुत्वा गुह शंकित मानसः। गुहस्य ये अनुचराः आसन् ते तु दूरतः दृष्टवन्तः यत् भरतः तथा शत्रुघ्नः तथा महती सेना तत्र शृङ्गबेरपुरं समागता। ते एतेन किंचित् विस्मयः सञ्जातः गुहस्य मनसि। यत् गुह
विदितवान् यत् पूर्वमेव ज्ञातवान् यत् रामचन्द्र लक्ष्मणेन सह यदा वनगमनं कृतवान् तदानीं तु तत्र केवलं भरत एव विद्यते, शत्रुघ्नश्च विद्यते, परन्तु भरत एव राजसिंहासनारोहणं करिष्यति। अतएव स एव राजा भविष्यति, स एव राजा भविष्यति। अतएव तस्य अयोध्यां परित्यज्य अत्रागमनं किमर्थम्? अतएव तस्य मनसि काचन शंका संजाता, शंकितमानसः। श्रुत्वा आगतं भरतं, भरतः आगतः इति श्रुत्वा गुहः शंकितमानसः। महत्या सेनया सार्धम् आगतो भरतः किल। भवतु रामचंद्र मेलनार्थं रामचंद्र यत्र विराजते भारद्वाजाश्रमे तत्र भरतः गमिष्यति, एतद् भवितुमर्हति। रामसन्दर्शनार्थं यतः रामचंद्रः यदा अयोध्यातः निष्क्रान्तः तदानीं भरतः मातुलालय आसीत्। स तु मातुलालये आसीत्, अतएव रामदर्शनं रामचन्द्रस्य सन्दर्शनं तस्य नाभूत्। परन्तु अत्र सेनाभिः सार्धम्, अत्र यदुक्तं महती सेना शत्रुघ्नपरिचोदिता, सेनाभिः सार्धं कुतः स अत्र समागतः? अत्र कारणं किञ्चित् अवश्यं भवितुमर्हति। अतः उक्तं महत्या सेनया सार्धम् आगतो भरतः किल। पापं कर्तुं न वा याति रामस्य अविदितात्मनः, रामस्य अविदितात्मनः, अविदितात्मनः रामस्य किमपि अनिष्टं साधयितुं किं गच्छति असौ। पापं नाम अनिष्टमत्र। यतः रामः न जानाति यत् भरतः तस्य सकाशं समागमिष्यति, उपस्थितो भविष्यति इति रामचन्द्रस्य एतत् अविदितम् आसीत्। अतएव रामस्य अविदितात्मनः, अविदितवृत्तान्तस्य रामस्य सकाशं किमर्थं स गच्छति? किं तत्र रामं प्रति अनिष्टकार्यसम्पादनस्य काचन इच्छा आसीत्? एतदेव तस्य मनसि, गुहस्य मनसि इयं शंका अजायत। अतः स कथयति अत्र पापं कर्तुं न वा याति रामस्याविदितात्मनः गत्वा तद्हृदयं ज्ञेयं यदि शुद्धस्तरिष्यति। गुहेन अत्र विचारितं चिन्तितं यत् गत्वा तद्हृदयं ज्ञेयं, भरतसकाशं गत्वा तस्य हृदयं नाम तस्य मनसि यो विचारः विद्यते, यो अभिलाषः विद्यते, तत् आदौ ज्ञातव्यम्। अतः हृदयं ज्ञेयम् इत्युक्ते तस्य मनसि यो विलासः, यो वा संकल्पः अस्ति तत्सर्वं वेद्यं, विदितव्यं, ज्ञेयं। तदनन्तरं स कथयति गुहः शुद्ध यदि स्तरिष्यति। यतः सेनाभिः सार्धं भरतः अत्र आगतः शत्रुघ्नेन च सह। तत्र राजकुलपुरोहिताः, अन्ये विप्रजनाः, राजमातरः अपि सन्ति। परन्तु नदीतरणं, गंगा नदीतरणं भविष्यति, तत्र तु नौकया आवश्यकता विद्यते। नौका अवश्यमेव स्यात्। नौकया विना नदीतरणं न भविष्यति। अतः स कथयति इदानीं तु तत्र गमनं भरद्वाज भरद्वाजपुरगमनं, भरद्वाज आश्रमगमनं सुसाध्यं न भविष्यति। तदर्थं तु नदीतरणम् अपेक्षितं। नदीतरणं तु नावा एव भविष्यति, नौकया एव भविष्यति। अतएव मया यदि नौकायाः प्रबन्धनं न क्रियते तदानीं तेषां तु भरतस्य, लक्ष्मणस्य तथा
शत्रुघ्नस्य तथा अन्येषां वा नदीतरणं न भविष्यति। अतएव स कथयति यदि तस्य भरतस्य मनसि अनिष्टं रामचन्द्रस्य किञ्चित् करिष्यामि इति संकल्पः न विद्यते, यदि तस्य मनः शुद्धं स्यात् तदानीम् एव अहं तरिष्यामि। अतः कथयति यदि शुद्धस्तरिष्यति गंगां नो चेत् समाकृष्य नावस्थिष्ठन्तु सायुधा ज्ञातयो मे समायत्ता पश्यन्तः सर्वतो दिशम्। सगते गंगां नो चेत् समाकृष्य गंगां न तरिष्यति नो चेत् समाकृष्य नाव तिष्ठन्तु सायुधा मम ज्ञातयो मे समायत्ता। स कथयति मम ज्ञातय मम परिजनाः ये सन्ति ते सर्वे मम आयत्ता एव मम अधीना एव। अतएव सर्वतो दिशं पश्यन्त ते सायुधा तिष्ठन्तु ते सायुधा तिष्ठन्तु नावः समाकृष्य। नावस्तु नौ नावौ नावः नौका समूहः तत्रैव घट्टे अवतारे अवतार इत्युक्ते तु घट्टम् एव अवतार इति कथ्यते। तत्रैव सर्वे तिष्ठन्तु सर्वा नौकाः तत्रैव तिष्ठन्तु नौकाद्वारा पारगमनं न भविष्यति। अतएव स आदिष्टवान् परिजनान् यत् सर्वे सर्वतो दिशं पश्यन्तः सर्वे सर्वतो दिशं पश्यन्तः तत्र तिष्ठन्तु इति सर्वान् समादिश्य गुहो भरतमागतः सर्वान् परिजनान् एतत् समादिश्य आदेशं कृत्वा गुह भरतमागतः भरतं प्रति भरतसकाशं गुह समागतः। उपायनानि संगृह्य विविधानि बहुन्यपि। उपायनानि यतः रामचन्द्रस्य अनुजः साक्षात् परमेश्वरः रामचन्द्रः तस्यानुजः अत्र समागतः तस्य राज्ये एव समागतः। अतएव तस्य अभ्यर्थनम् अवश्यमेव सत्कारः अवश्यमेव विधातव्यः। अतएव उपायनानि उपहारान् संगृह्य विविधानि उपायनानि संगृह्य बहुन्यपि विविधानि तथा परिमाणतः बहुन्यपि उपायनानि संगृह्य प्रययौ ज्ञातिभिः सार्धं बहुभिर् विविधायुधैः। यतो किमर्थम् अत्र आगतवान् सत न जानाति गुह न जानाति किमर्थं ससेनस्य समागतः। अतएव युद्ध संभावना स्यात् युद्धं कर्तुं समागतः अतएव अहमपि तत्र सज्जीभूय गच्छामि इति स चिन्तितवान् गुह। अतएव अत्रोक्तं विविधानि बहुभिर्विविधायुधैः ज्ञातिभिः सार्धं स प्रययौ। स गुह तत्र गंगायास्तटे यत्र विराजमानः स भरतः शत्रुघ्नेन सह तथा अन्यैः सर्वैः तत्र स प्रययौ ज्ञातिभिः सार्धं। तस्य गुहस्य ये ज्ञातयः परिजनाः आसन् तैः सह बहुभिर्विविधैः आयुधैः स तु सज्जीभूय तत्र गतवान्। निवेद्य उपायनान्यग्रे भरतस्य समन्ततः दृष्ट्वा भरतमासीनं सानुजं सह मन्त्रिभिः चीराम्बरं घनश्यामं जटामुकुटधारिणं राममेवानुशोचन्तं राम रामेति वादिनं ननाम शिरसा भूमौ गुहोहोमिति चाब्रवीत्। यावदेव भरतसन्निधौ स समागतः तदानीं तस्य मनसि पूर्वतः या आशंका आसीत् सा आशंका तु अपगता। स स्पष्टं ज्ञातवान् यत् अयं भरतः शत्रुघ्नेन सह युद्धं कर्तुम् अत्र न समागतः। दृष्ट्वा भरतमासीनं सानुजं सह मन्त्रिभिः
निवेद्य उपायनानि अग्रे भरतस्य समन्ततः, भरतस्य अग्रे समन्ततः चतुर्षु दिक्षु उपायनानि स निवेदितवान्। स भरतः स गुह भरतस्य सविधे उपायनानि उपहारद्रव्याणि सर्वाणि निवेदितवान्। यतः ते बहुदूरतः समागतः, अतएव आदौ तेषां सत्कारः विधातव्यः, अतएव उपायनानि उपहारान् स निवेदितवान्। तदनन्तरं साक्षात् यावदेव स भरतं दृष्टवान् तत्क्षणमेव तस्य मनसि मनतः तस्य मनसः सर्वा शङ्का अपगताः। कीदृशं भरतं स दृष्टवान्? अत्र स्पष्टमुक्तं चीराम्बरं घनश्यामं जटामुकुटधारिणम्। चीराम्बरं, चीरवस्त्रं योगिभिः यद् वस्त्रं धार्यते, अन्यत्र अस्ति बल्कलधारिणम्। चीरं तु वस्त्रं, वस्त्रस्य नाम यद् योगिभिः धार्यते, तद्वस्त्रं धारयित्वा एव स अत्र समागतः। स भरतः घनश्यामं, तस्य तु गात्रवर्णं श्यामलं, घनश्यामं, घन इव श्यामं, घन नाम मेघाः, मेघा इव श्यामं श्यामल वर्ण विशिष्टम आसीत् तस्य शरीरं देहकान्तिः। तथा जटामुकुटधारिणं, तस्य मुकुटं, यद्यपि स राजा परन्तु तस्य मस्तके जटा एव मुकुटरूपेण विराजते। जटामुकुटधारिणम् एतद् दृष्ट्वा तु तस्य मनसि किञ्चित् विस्मयः सञ्जातः। अयं भरतः तु युद्धं कर्तुं न समागतः। तदनन्तरं स श्रुतवान् राममेव अनुशोचन्तं राम रामेति वादिनं, सर्वदैव स राम राम इति कथयन् आसीत्। तथा यतः रामचन्द्रः अयोध्यां परित्यज्य, राजप्रासादं परित्यज्य, राजसिंहासनं परित्यज्य, राजवैभवं परित्यज्य वनं गतवान्, वनं गत्वा तत्र अशेषं दुःखम् एव अनुभवति सीतया लक्ष्मणेन सह। अतएव तस्य मनसि, भरतस्य मनसि अत्यन्तं दुःखं, गभीरं दुःखं सञ्जातम्। अतएव स अनुशोचन्तं, शोकं प्रकटयन् आसीत्, शोकं प्रकटयन् आसीत्। यतः रामचन्द्रः राजाधिराजः, रामचन्द्र साक्षात् परमेश्वरः, रामचन्द्र राजा अयोध्याधिपति। अतएव एतादृशं कष्टं स सहते, एतत्तु अतीव पीडाकरं दुःखप्रदायकम्। अतएव स अनुशोचनं कुर्वन् आसीत्। तादृशं भरतं दृष्ट्वा, शत्रुघ्नसहितं भरतं दृष्ट्वा शिरसा ननाम, भूमौ शिरसा भूमौ पतितः सन् साष्टांग प्रणिपातं कृत्वा स किम् अब्रवीत् गुहोऽहम् इति। तो साष्टांग प्रणिपातं कृत्वा शिरसा भूमौ ननाम, भूमौ शिरसा ननाम। शिरः तो साष्टांग प्रणाम विषये तो सर्वदा शिरसा एव प्रणामः क्रियते। यदा पंचांग प्रणामः तदानीं शिरसा भूमिस्पर्शो भवति, यदा साष्टांग प्रणिपातः तावदपि भूमिसंस्पर्शो भवति शिरसः। तत्र भूमौ शिरसा ननाम गुहोऽहमिति चाब्रवीत्। स उक्तवान् यत् अहं गुह, केवलं गुह इति उक्तवान्। रामचन्द्रस्य अहं सखा तथा निषादाधिपति एवं तु स न उक्तवान्, केवलम् उक्तवान् अहं गुह। केवलं परिचयं नाममात्रेण एव परिचयम् अदात्। शीघ्रमुत्थाप्यो भरतो गाढमालिङ्ग्य सादरं पृष्ट्वा अनामयम् अव्यग्रः सखायम् इदमब्रवीत्। इयमेव शिष्टाचार परंपरा।
भरतः तदानीं किं कृतवान् यतस्य साष्टांग प्रणिपातं कृतवान् तस्य उत्थापनम् आदौ विहितवान्। शीघ्रम् उत्थाप्य भरतो गाढम् आलिङ्ग्य सादरम् भूमितः तमुत्थापितवान्। उत्थापनं कृत्वा उत्थाप्य गाढम् आलिङ्ग्य सादरम् गाढम् आलिङ्ग्य आलिङ्गनं कृतवान्। यतस्य रामचन्द्रस्य प्रियसखा रामचन्द्रस्य प्रियसखा अतएव आलिङ्गनं कृतवान् गाढं दृढतया। पृष्ट्वा अनामयम् अव्याघ्रम् अव्यग्र तस्य मनसि तु चाञ्चल्यं नास्ति। तस्य भरतस्य मनसि किमपि चाञ्चल्यं नासीत्। अतएव अव्यग्र अनामयं पृष्ट्वा अनामयं नाम तस्य कुशलम्। आमय इत्युक्ते तु व्याधि निरामय नास्ति आमय इति निरामय। अत्र तु आमयम् अनामयं न आमयम् अनामयं नाम तस्य कुशलं स्वस्थतां पृष्ट्वा जिज्ञास्य सखायम् इदम् अब्रवीत्। इदम् अब्रवीत् सखायं तं गुहम् भ्रातस्त्वं राघवेणात्र समेतः समवस्थितः। तस्य मनसि केवलं रामचिन्तनम् एव। स तु पूर्वतः एव विदितवान् स भरतः यत् रामचन्द्रः अपि अत्र शृङ्गवरपुरम् आगत्य रात्रिवासं कृतवान्। गङ्गातरणात् पूर्वम् अत्रैव शिबिरं संस्थाप्य रात्रिवासं कृतवान्। एतत् सर्वं तस्य विदितमासीत् ज्ञातमासीत्। अतएव स कथयति भरतः कथयति भ्रातः तं गुहं सम्बुध्य कथयति हे भ्रातः त्वं राघवेणात्र समेतः राघवेण रामचन्द्रेण अत्र समेतः तथा समवस्थितः। समेत इत्युक्ते सम्मिलितः तथा समवस्थितः अवस्थानं त्वं कृतवान्। समवस्थितः तथा समेतः तथा रामेण आलिङ्गितः राघवेण परमेश्वरेण रामेण त्वम् आलिङ्गितः सार्द्रनयनेन अमलात्मना। रामचन्द्रस्य परिचयः कीदृशः रामचन्द्रः अमलात्मनः। तस्य मनसि अत्र आत्मा इत्युक्ते तु मनः तस्य मनसि किमपि मलं नासीत्। अतएव अमलात्मना रामेण सार्द्रनयनेन अश्रुनयनेन। किमर्थं यतः रामचन्द्रस्य गुहं प्रति आसीत् अनुरागः आन्तरिकः अनुरागः गभीर अनुरागः। अतएव तस्यैव अनुरागस्य एव अत्र निदर्शनं यत् आलिङ्गनकाले रामचन्द्रस्य परमात्मनः अपि रामचन्द्रस्य नेत्रम् अश्रुयुक्तम् अभूत्। सार्द्रनयनेन अमलात्मना रामेण स आलिङ्गितः। भरतः एवं गुहम् उद्दिश्य उक्तवान्। तदनन्तरं गुहस्य एतादृशो भाग्योदयः अभूत् यः स भरतः स्पष्टं कथयति। स कथयति धन्योऽसि कृतकृत्योऽसि यत्त्वया परिभाषितः। त्वया रामचन्द्रः परिभाषितः। रामचन्द्रेण सह तव संलापः जातः कथोपकथनम् अभूत्। त्वया परिभाषितः रामचन्द्रः त्वया परिभाषितः रामचन्द्रः त्वया सह आलापं कृतवान्। अस्मात् कारणात् त्वं धन्योऽसि कृतकृत्योऽसि। यतः रामचन्द्र साक्षात् परमेश्वरः। परमेश्वरः स्वयं यदि केनचित् मनुष्येण सह गुहेन गुहतु तेन सह आलापं करोति तदानीं तु तस्य सुमहान् भाग्योदयः इति स्पष्टमेव अत्र नास्ति कश्चन सन्देहः।
कृत्यम यद अवशिष्टम तत्तु कृतमेव। कृत्यानि यानि अवशिष्टानि भगवद दर्शनेन तानि सर्वाणि तु कृतानि एव भवन्ति। अतएव कृतकृत्य कृत्यानि कृतानि येन सकृतकृत्यः तस्य कर्तव्यं किमपि अवशिष्टं न विद्यते। यतः परमेश्वरस्य साक्षात् दर्शनं तेन लब्धं न केवलं परमेश्वरेण रामचन्द्रेण स आलिङ्गितोऽपि। अतएव तस्य जीवने किमपि अवशिष्टं कर्म न विद्यते, जीवनं तस्य सफलं सञ्जातम्। अतएव धन्योऽसि कृतकृत्योऽसि यत्त्वया परिभाषितः रामो राजीव पत्राक्षो लक्ष्मणेन च सीतया। रामो राजीव पत्राक्षो त्वया परिभाषितः, त्वया सह संलापः अभूत् तथा परिभाषितो रामो राजीव पत्राक्ष। रामस्य एतद् विशेषणं राजीव पत्राक्ष। राजीव इत्युक्ते तु पद्मं, राजीवं नाम पद्मं, तस्य पत्रम् इव अक्षिजुगलं यस्य उत्फुल्ल कमलमिव यस्य नेत्रजुगलं स एव राजीव पत्राक्षो। राजीवस्य पद्मस्य पत्रमिव दलमिव नयनजुगलं यस्य स एव राजीव पत्राक्षो। विशाल नयन उत्फुल्ल नयन अयमेव अर्थः। लक्ष्मणेन सीतया सह, लक्ष्मणेन सीतया सह तब आलापः जातः। यत्र रामस्त्वया दृष्टः तत्र मां नय सुब्रत। त्वया गुहमुद्दिश्य स कथयति, गुहमुद्दिश्य भरतः कथयति यत्र रामस्त्वया दृष्टः, त्वया यत्र रामः दृष्टः। रामः अकस्मादेव सहसा एव तत्र समागतः। अतएव रामेण सह तव यत्र सम्मेलनम् अभूत् तत्र मां नय। हे सुब्रत, सुशोभनं व्रतं यस्य तस्य एतदेव व्रतं यत् राम कैंकर्यं, रामदासत्वं, रामस्य दासत्वं तस्य तस्य सम्पादनं, तस्य रामस्य यत् निर्देशः स निर्देशस्य परिपालनम् एव तस्य व्रतम्। अतएव सुब्रत इति गुहस्य, गुहं प्रति तस्य भरतस्य संबोधनपदं हे सुब्रत। सुशोभनं व्रतं यस्य एतदेव तस्य व्रतं रामस्य तु अनुराग संपादनम्। अतएव तत्र मां नय सीतया सहितो यत्र सुप्तस्तद्दर्शयस्व मे। यतः पूर्वमेव स विदितवान् विज्ञातवान् स भरतः यत् रात्रिवासम् अत्र कृतवान् शृङ्गवीरपुरे। तत्र भूमिशय्या यतः स वनवासी, अतएव गृहाभ्यन्तरे स वासं न करिष्यति। अतएव अत्रैव भूमिशय्यां स कृतवान्। अतएव यत्र रामचन्द्रः सीतया सह भूमिशय्यां कृतवान् तत्स्थानं मां नय, तत्प्रदर्शयस्व। सीतया सहितो यत्र सुप्तस्तद्दर्शयस्व मे, तत्स्थानं मे मह्यं दर्शयस्व। यत्र सीतया सहितो सुप्तः स रामचन्द्रः। त्वं रामस्य प्रियतमो भक्तिमानसि भाग्यवान् इति संस्मृत्य संस्मृत्य रामं साश्रुविलोचनः। गुहेन सहितस्तत्र यत्र रामस्थितो निशि ययौ ददर्श शयनं शयनस्थलं कुशसमास्त्रितम्। त्वं रामस्य प्रियतमो भक्तिमानसि भाग्यवान्। भरतः गुहमुद्दिश्य कथयति त्वं भाग्यवान्। अत्र भाग्यं प्रति कारणं रामचन्द्रे तव अविचलिता भक्ति। भाग्यं प्रति एतदेव कारणम्। भक्तिस्तु आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ भगवद्गीतायाम् एतत् कृतम् उक्तम् भगवता श्रीकृष्णेन यत् ज्ञानी अपि भक्तो भवति आर्तो अपि जिज्ञासु अपि
परंतु सर्वे एव भाग्यवन्तः यतः सर्वे केनापि प्रकारेण भगवतः परमेश्वरस्य भक्तः परंतु तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते। अतएव रामचंद्रे यतः तस्य अविचलिता भक्ति अतएव विशिष्यते स एव भाग्यवान। परित्राणाय दुःखतः परित्राणाय भगवतः भक्ता सामान्यतो मनुष्या भवन्ति परंतु न तो दुःखतः त्राणार्थम संकटात् त्राणार्थम परंतु तस्य अविचलिता भक्ति एक भक्ति उद्देश्यं विना यदि भक्तिर्भवति अहैतुकी भक्ति यत् श्री रामकृष्ण भगवत पादैरुक्तम अहैतुकी भक्ति हेतुं विना केवलं भगवती प्रीति तत्र कापि वाञ्छा कापि वासना न विद्यते एतद्भवतु तत् न भवतु एतादृशी विचारणा यस्य मनसि न विद्यते परंतु सहजतया एव भगवती भक्तिमान स एव प्रशस्यः। अत्र स एव कथयति भरतः त्वं रामस्य प्रियतमो भक्त रामस्य प्रियतमो भक्तिमानसि भाग्यवान इति संस्मृत्य रामं साश्रु विलोचन। रामचंद्रम संस्मृत्य बारं रामचंद्रस्य संस्मरणं तस्य भरतस्य भवति रामं साश्रु विलोचन गुहेन सहित तदानीं स तत्स्थानं समागतवान् यत्र रामचंद्रः सीतया सह रात्रिवासं कृतवान्। गुहेन सहितस्तत्र यत्र राम स्थितो निशि गुहेन सहित गुह समविव्याहारेण तत्स्थानं स समागतवान् यत्र निशियापनं निशि राम स्थितो निशि रामः निशि स्थित निशा काले तत्र अवस्थानं कृतवान्। ययौ तत् ददर्श तत्स्थानं स ययौ स भरतः गुहेन सह तथा ददर्श दर्शनं कृतवान् शयनस्थलं कीदृशं शयनमासीत् कुशसमास्त्रितं। रामचंद्र स तु साक्षात् परमेश्वर स राजा राजाधिराज अयोध्याम् एव अयोध्यायाम् एव तस्य निवासः आसीत्। तत्र तु राजपर्यङ्के एव महामूल्ये पर्यङ्के एव स शयनं कुर्वन् आसीत् परन्तु स यदा वनवासम् अङ्गीकृतवान् वनवासी भूत्वा तत्र तु पर्यङ्कशयनं न कथमपि सम्भवति। इदानीं तु तस्य शयनं कुशसमास्त्रितं तस्य शय्या कुशसमास्त्रिता आसीत्। सीताभरण संलग्न स्वर्णबिन्दुभिरञ्चितं तस्य शयनस्थलम् आसीत् कुशसमास्त्रितं तथा सीतया सह स तत्र शयनं कृतवान्। सीता आभरण संलग्न स्वर्णबिन्दुभिरञ्चितम् आसीत् तत् शयनस्थलम्। तत्र सीता देवी अपि शयनं कृतवान्। सीता तु सालङ्कारा आसीत् तस्या सुवर्णालङ्कारे स्वर्णबिन्दुभिरञ्चितं सुवर्णालङ्कारतः क्षुद्र चूर्णानि एव तत्र पतितानि। एतदेव अत्र उक्तं सीता आभरण संलग्न स्वर्णबिन्दुभिरञ्चितं तत् शयनस्थलम्। तस्मिन् शयनस्थले केचन बिन्दवः सुवर्णबिन्दवः पतिताः आसन्। दुःखसन्तप्त हृदयो भरतः पर्यदेवयत् परिदेवनं नाम दुःख प्रकाशं कृतवान् खेदं प्रकटितवान्। दुःखसन्तप्त हृदय किमर्थं दुःखसन्तप्त हृदय अत्र तु पश्चादेव उच्यते। यतः स रामचंद्र अयोध्या निवासी राजप्रासाद निवासी तथा सीता देवी तु तस्या एव शक्तिरूपिणी रामचंद्रस्य तस्य रामचंद्रस्य एव शक्तिरूपिणी परमेश्वरी जगज्जननी। परंतु
तस्या एतादृशी दशा अभूत। एतादृशं कष्टं स रामचंद्र सहनं कष्टस्य सहनम् एतादृशस्य कष्टस्य सहनं स कृतवान् रामचंद्र। एतादृशस्य कष्टस्य सहनं कृतवती सा सीता देवी। अतः एतत् संस्मृत्य तस्य महादुःखम् अभूत्। एतदेव अत्र विलापं कृतवान् पर्यदेवयत् नाम विलापं कृतवान् भरतः। दुःख संतप्त हृदय, दुःखेन संतप्तं हृदयमासीत् तस्य। अहो अतिसुकुमारी या सीता जनकनन्दिनी प्रासादे रत्नपर्यङ्के कोमलास्तरणे शुभे रामेण सहिता शेते सा कथं कुशविष्टरे सीता रामेण सहिता दुःखेन मम दोषतः। कथयति तस्य दुःख कारणं संतप्त दुःख संतप्त हृदयो भरतः। अत्र कारणं स्वयमेव भरतो ब्रूते यत् एतदेव कारणं मम मनसि दत् महादुःखम् अनुभूतं तस्य एतदेव कारणं। प्रासादे अहो अतिसुकुमारी या सीता जनकनन्दिनी, जनकनन्दिनी सीता अतिसुकुमारी कोमल शरीरा, परंतु सा कोमला शरीरा सत्यपि एतादृश कुशासने कुशविष्टरे कुशशय्यायाम् एव रात्रियापनं कृतवती। अतएव महादुःखमेतत् रामेण सहिता शेते सा कथं कुशविष्टरे। विष्टरम् इत्युक्ते तु आसनम् एव भवति, परन्तु अत्र शय्यार्थे एव शयनार्थे एव तस्य प्रयोगः कृतः। कुशविष्टरे कथं सा शेते, कुशशय्यायां कथं सा शेते। तथा सीता रामेण सहिता दुःखेन शेते, कष्टम् एव अनुभूतवान् रामचन्द्रस्तथा सीता देवी अत्र कुशशयन काले। अत्र भरतः कथयति मम दोषतः एव रामचन्द्रस्य सीतादेव्या एतद्यत् कष्टसहनं तत्र कारणम् अहमेव मम दोषतः। धिङ्मां जातोऽस्मि कैकेय्यां पापराशि समानतः। तस्य दोषः, भरतस्य दोषः कुत्र? स स्वयं कथयति यतोऽहं कैकेय्यां जातोऽस्मि, कैकेयी मम माता, कैकेयी कारणात् एव रामचन्द्रस्य तथा सीतादेव्या एतादृश कष्टसहनम्। अतएव परोक्षतः अहमपि तेषाम् अथवा तयोः दुःखानुभवं प्रति कारणम्। अतः स कथयति धिङ् मां धिक् जातोऽस्मि कैकेय्यां, यतोऽहं कैकेय्यां कैकेयी पुत्रः, कैकेयी गर्भे मम जन्म अभूत्। अतएव अहं स कथयति मां धिक् पापराशि समानतः, पापराशि तुल्य अयम् इयं कैकेयी। अन्यथा तु एतादृश संकल्पः तस्य मनसि, तस्याः कैकेय्याः मनसि न कथमपि भवितुमर्हति। रामचन्द्रस्य परमेश्वरस्य कष्टं भवतु, मम पुत्रस्य भरतस्य एव राजसिंहासनलाभो भवेत्। एतादृश संकल्पः, एतादृशी वासना कथमपि न भवितुमर्हति। अतः यतः एतादृशी वासना तस्य मनसि संजाता, अतः सा कैकेयी अवश्यमेव पापराशि समाना, पापसमूह समाना। मनसि एव यतः महापापः विराजते, महापापं विराजते स्म, अतएव सा पापराशि समाना आसीत्। अस्मादेव हेतोः तस्या मनसि एतादृशो विचारः संजातः यत् रामचन्द्रस्य वनगमनं भविष्यति 12 वर्षकृते, मम पुत्रस्य भरतस्य एव सिंहासनो लाभो भवेत्। अतएव स धिङ् माम् इति कथयति भरतः। धिक्कारवचनं स उच्चारयति आत्मानं प्रति। मन्निमित्तमिदं क्लेशं रामस्य परमात्मनः। यद्यपि क्लेशशब्दस्य एव पाणिनीयदृष्ट्या प्रयोगः पुंलिङ्गे एव भवति, परन्तु अत्र किञ्चित्
अपाणिनीय प्रयोगोपि दृश्यते। मन्निमित्तं इदं क्लेशः अयं क्लेशः इति स्यात्, परन्तु एतादृशे ग्रन्थे तु किञ्चित् अपाणिनीय प्रयोगोपि दृश्यते। स एव अत्र अस्ति, क्लेशशब्दस्य अत्र नपुंसकलिङ्गे एव प्रयोगः जातः। मन्निमित्तम् इदं क्लेशं रामस्य परमात्मनः, ओहो अतिसफलं जन्म लक्ष्मणस्य महात्मनः, राममेव सदान्वेति वनस्थमपि हृष्टति। स तु तेन सह आत्मना सह भरतः आत्मना सह लक्ष्मणस्य तु तुलनां करोति। स कथयति अहं तदानीं नासं तत्र अयोध्यायाम् अहं नासं तदानीं यदा रामचन्द्रस्य वनगमनम् अभूत्। रामचन्द्रः सीतया तथा लक्ष्मणेन सह अयोध्यातः निष्क्रान्तः। रामचन्द्रेण सह स लक्ष्मणः अपि वनगमनं कृतवान्। तस्य लक्ष्मणस्य तु सफलं जन्म स कथयति। पुनरपि कथयति अयं न सामान्यो मनुष्यः स लक्ष्मणः, स तु महात्मा, स तु परमात्मसदृशः। वयं तु सर्वे जानीमः परमात्मनः एव सर्वे अंशभूताः, लक्ष्मणस्तथा भरतस्तथा शत्रुघ्नः। रामचन्द्रस्तु साक्षात् परमेश्वरः, परमेश्वरस्य अंशसम्भूता अंशावतारा एते लक्ष्मणः शत्रुघ्नः भरतश्च। अतएव स महात्मा, लक्ष्मणस्य महात्मनः जन्म यतः राममेव सदान्वेति। अत्र भरतः कथयति तस्य महाभाग्योदयः जातः। कुतः? रामम् एव सदा अन्वेति, रामस्य अनुगमनं सदा स करोति, अनुएति अनुगमनं करोति। वनस्थमपि रामम् अनुगच्छति अनुगमनं करोति स लक्ष्मणः। अतएव लक्ष्मणः महाभाग्यवान्। वनस्थमपि स सदान्वेति रामं तथा हृष्टधीः। एतदेव विशेषणम् अत्र प्रदत्तम्। दुःखेन स कालयापनं करोति, वनप्रदेशे रामचन्द्रस्य अनुगमनं करोति, दुःख समाकुलितमानसः सन् स एतत् करोति, रामचन्द्रस्य अनुगमनं करोति। एतत्तु न, अत्र उच्यते हृष्टधीः, हृष्टबुद्धिः, आनन्दित मनः सन् स एतत् करोति। तस्य मनसि कोऽपि खेदो नास्ति, यतः स परमेश्वर रामचन्द्रेण परमेश्वरेण सह सर्वदैव विराजते। अतएव स हृष्टधीः। अहं रामस्य दासाये तेषां दासस्य किङ्करः, यदि स्यां सफलं जन्म मम भूयान्न संशयः। इदानीं स कथयति भरतः यतहं रामस्य ये दासाः सन्ति तेषां यो दासः तस्य दासस्य अहं किङ्करः दासः भृत्यः। रामस्य ये दासाः सन्ति, रामस्य ये भृत्याः अनुचराः किङ्कराः, तेषां दासानां यो दासः तस्य दासस्य अहं दासः किङ्करः। आत्मनः एव विनयम्, अतिविनयं सुविनयम् एव प्रदर्शयति स लक्ष्मणः। यदि स्यां, यदि भवेयम्, यदि अहं, भरतः कथयति यदि अहं भवेयम् तस्य दासानुदासः, तदानीं मम जन्म सफलं भूयात्, अत्र न संशयः। अतएव अत्र कैङ्कर्यम् एव प्रदर्शितम्। अस्माकं तु शास्त्रेषु कैङ्कर्य अहं दासः, यथा तत्र प्रसिद्धे पद्ये अस्ति देहबुद्ध्या दासोऽहम्, तथा भावविषये कञ्चित् भावमाश्रित्य भगवद्भक्तिं भक्ताः कुर्युः।
भावमाश्रित्य श्रीरामकृष्ण भगवत्पादैरुक्तं रामकृष्ण भगवत्पादैरुक्तं कमपि भावम् आश्रित्य एव भगवदनुशीलनं भक्तेरनुशीलनं कर्तव्यम्। शांत भाव, दास्य भाव, वात्सल्य भाव, मधुर भाव एवं भावाश्रय करणीयः। अत्र तु स कथयति दासस्य किंकर अहम भविष्यामि। अतएव दासभावं समाश्रित्य हनुमानेव रामचंद्रस्य दास्य भक्तेः निदर्शनभूतः। दास्य भक्तेः निदर्शनभूतः आसीत् स हनुमानः। अत्र स कथयति भरतः अहमपि यदि तथा भवितुम् अर्हामि तदानीं मम जन्म सफलं भवेत्। यदि स्याम यदि भवेयम्, अत्र तु विधिलिङ्ग् लकारे, विधिलिङ्ग् लकारे तु संभावना अपि भवति, सूचयति, संभावनां सूचयति विधिलिङ्ग् लकारः। अतः स कथयति यदि स्याम् अहं दासस्य किङ्करः रामचन्द्रस्य दासानुदासः यदि अहं भविष्यामि तदा मे जन्म सफलं स्यात्। भृत्य सर्वदा तु प्रभोः अनुगतः भवति, तस्य स्वातन्त्र्यं न विद्यते। वयं तु कर्तृत्वभावं समाश्रित्य सर्वकर्माणि कुर्मः। अस्मासु तु कैङ्कर्यं नास्ति। वयं न किङ्कराः, वयं तु प्रभवः। भगवान् एव साक्षात् प्रभु, निग्रह अनुग्रह समर्थ, तस्यैव कर्तृत्वं विद्यते, तस्यैव सामर्थ्यं विद्यते। वयं तु किञ्चित् सामर्थ्यवन्तः भूत्वा एवं चिन्तयामः यद् वयं कर्तारः, वयं निग्रहानुग्रहे समर्थः। एतत्तु अस्माकम् अभिनयस्य एव लक्षणम्। अतः स उपदिशति भरतः यत् न केवलं रामस्य भक्तः अहं भवितुमिच्छामि, परन्तु रामस्य दासानुदासः। एतेन तस्य विनयः एव, अतिविनयः एव प्रकटितः। यदि कश्चन भक्तः एवं चिन्तयति यत् अहं भगवतः एतादृशो भक्तः, अतएव तदानीं तस्य मनसि तु कर्तृत्वबुद्धिर्नायाति, सर्वमेव तदिच्छया एव प्रचलति अस्मिन् जगति। यथा उपनिषत्सु अस्माभिः ज्ञातम् उपनिषद्वचनेभ्यः उपनिषदाम् उपदेशतः यत् तज्जलानिति शान्तोपासीत। अस्माकं मनसि तु शान्तिर्नास्ति, प्रसन्नता नास्ति, सर्वदैव चाञ्चल्यं पदं कुरुते। अत्र कारणम् एतदेव यत् अस्मिन् एतद्वचसि अस्माकं विश्वासो नास्ति, निश्चयो नास्ति यत् भगवान् एव सर्वकर्म प्रवर्तकः अस्मिन् जगति। यदेव प्रचलति, यदेव भवति, सर्वत्र श्री भगवान् एव कारणम्। तदिच्छया एव सर्वं प्रचलति। तदिच्छां विना वृक्षस्य चलनमपि न भवति। यदुक्तं श्रीरामकृष्ण भगवत्पादैः। एतादृशी महती आस्था, महान् विश्वासः यदि कस्यचित् भवति भक्तस्य, तदानीमेव तस्य जीवनं सफलं भवति। एतदेव उच्यते अत्र भरतेन। भगवान् श्रीरामचन्द्रः सर्वेषाम् अस्माकं कल्याणं विदधातु इति सम्प्रार्थ्य अत्रैव अस्माकं प्रवचनं समाप्तिम् एतु। ॐ रामाय रामचन्द्राय रामभद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः।